व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदया सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पञ्चमाध्यायस्य प्रथमपादस्य विचारः चलति। अद्य विचारः भवति अध्यर्धपूर्वदिगो लुगसंज्ञायाम् इति सूत्रस्य। सूत्रेऽस्मिन् कः विचारः इति विषये पूर्वं काशिकादृष्ट्या विचार्यते। काशिकाकारः कथयति यत् अत्र पूर्वसूत्रात् तत्र आर्हादगोकुच संख्या परिमाणात् ठक् इति सूत्रात् आर्हात् इत्यस्य अनुवृत्तिर्भवति। तेन अध्यर्ध शब्दः पूर्वः यस्मिन् तस्मात् अध्यर्ध पूर्वात् प्रातिपदिकात् दिगोश्च परस्य आर्हीयस्य लुक् भवति असंज्ञा विषये इति सूत्रार्थः अस्य वर्तते। तत्र प्रयोगः भवति अध्यर्धकंसम्। अध्यर्धकंसम् इत्यत्र किमस्ति? अत्र क्षम्यताम्, अत्र अध्यर्ध पूर्वात् दिगोर्लुगसंज्ञायाम् इत्यत्र यत् अध्यर्धकंसम् इति प्रयोगम् अत्र दत्तं, प्रयोगः अत्र दत्तः वर्तते। अत्र अध्यर्धरूढम् अर्धम् अध्यारूढम् अर्धं यस्मिन् तत् अध्यर्धम् इति अध्यर्ध शब्दस्य अर्थः भवति। अत्र प्रादिभ्यो धातुजस्य इत्यादि वार्तिकेन अत्र बहुव्रीहि समासः पूर्वपद पूर्वखण्ड उत्तरपदलोपः भवति। अध्यर्धेन कंसेन क्रीतम् इति विग्रहे अत्र पूर्वं यत् सूत्रम् आगतम् आसीत् कंसाट् ठन्, तेन सूत्रेण अत्र ठन् प्रत्ययः भवति। तेन अध्यर्ध कंसिकम् इति रूपं जायते। अनन्तरम् अध्यर्थपूर्वाद्दिगोर्लुगसंज्ञायाम् सूत्रेण तस्य लोपः भवति, लुग् भवति इति तस्य तात्पर्यम् आयाति। तत्र एवमेव द्विकंशं त्रिकंशम् अर्ध्यर्धशूर्पं द्विशूर्पं त्रिशूर्पम् इति अत्र विग्रहः वर्तते। अत्र द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पं द्विशूर्पेण द्वौ शौर्पिकम् इति मा भूत्, एतदर्थम् अत्र अयं विग्रहः कृतः वर्तते। अत्र द्वाभ्यां कंशाभ्यां क्रीतः तर्हि ठक् प्रत्ययः भवति, तस्य लुक् अनेन भवति। एवम् अग्रेपि तथैव बोध्यम् इति अत्र विचारितं वर्तते। एवं द्वाभ्यां शूर्पाभ्यां क्रीतम् इत्यत्र त्रिभिः शूर्पैः क्रीतम् एवं रूपेण अत्र कथितमस्ति। असंज्ञायाम् इति कथनात् पाञ्चलौहितिकं पाञ्च
पाञ्चकलापिकम् अत्र लोपः न भवति संज्ञायाः विषयस्य संज्ञाविषयस्य सत्त्वात्। लोहिनी शब्दस्य अत्र भाष्याढे तद्धिते इति सूत्रेण अत्र पुनरुद्भावः भवति, तेन लौहितिकम् इति जायते। प्रत्ययान्तस्य विशेषणम् अत्र असंज्ञाग्रहणं वर्तते, तस्य तात्पर्य न चेत् प्रत्ययान्तं संज्ञा, अर्थात् प्रत्ययान्तं यद् भवति तत् संज्ञास्वरूपं न प्राप्नुयात्। अध्यर्थशब्दः संख्यैव किमर्थं भेदेन उपादीयते इति प्रश्नविषये कथयति ग्रन्थकारः। ज्ञापकार्थं क्वचिदस्य संख्याकार्यं न भवति इति ज्ञापयति। अत्र संख्यायाः क्रियाभ्यां वृत्तिगणने कृत्व सुच इति विषये तस्य ग्रहणं तथा न भवति एवं रूपेण अत्र काशिकाकारेण अत्र प्रतिपादितं। भाष्यकारः एतस्मिन् विषये किं विचारे तावत् वयं कथयामः। अत्र भाष्यकारः कथयति द्विगोर्लुक्युक्तम् इति वार्तिकं वर्तते। तद्विषये कथयति भाष्यकारः, तत्र तावद् उक्तं द्विगोर्लुकि तन्निमित्तग्रहणं, द्विगोर्लुकि तन्निमित्तग्रहणं करणीयं। किं तात्पर्यम् एतस्य? अर्थविशेष असंप्रत्यये अतन्निमित्तादपि, एतद् वार्तिकं पूर्वम् आगतम् आसीत्। अर्थविशेषा संप्रत्ययता अर्थविशेषस्य असंप्रत्ययः भवति तथा ज्ञानं न भवति, तस्याम् अवस्थायाम् तस्मिन् अतन्निमित्तादपि कार्यं भवति इति वार्तिकस्य स्वरूपम् आयाति। एतद्विषये भाष्यकारः अग्रे कथयति, इहापि द्विगोः लुकि तन्निमित्तग्रहणं कर्तव्यम्। द्विगोर्लुक् विषये तन्निमित्तकस्य प्रत्ययस्य लोपः भवति, द्विगुनिमित्तकस्य प्रत्ययस्य लोपः भवति एवं रूपेण करणीयं। तेन अर्थः कः स्यात्? द्विगोर्निमित्तं यः तद्धितः तस्य लुक् भवति, एवं एतस्य अर्थः भवति। तेन यः कश्चन तद्धितप्रत्ययः द्विगोर्निमित्तरूपेण तत्र गृहीतः नास्ति, तस्य लुक् न भवति। तेन किं स्यात्? इह मा भूद्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पं द्विशूर्पेण क्रीतं द्विशौर्पिकं त्रिशौर्पिकम्, अर्थात् द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पम् अत्र द्विशूर्पेण अत्र द्विशूर्पशब्दः अत्र यद् वर्तते, द्वाभ्यां शूर्पाभ्यां क्रीतम् इत्यत्र तु यः प्रत्ययः भवति तस्य लुक् अत्र भवितुमर्हति, किन्तु द्विशूर्पेण क्रीतम् इत्यत्र यः तद्धित प्रत्ययः भवति सः द्युगुनिमित्तकः नास्ति, अतः अत्र लोपः न भविष्यति। तेन द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पम् इत्यत्र अत्र यत् सूत्रं वर्तते अत्र कार्यविधायकं, तत्सूत्रं किमस्ति? शूर्पादयन्यतरस्याम् इति अत्र वर्तते। शूर्प शब्दात् अय् प्रत्ययः भवति, तेन शौर्पं शौर्पिकम् इति भवति। तेन तत्र शूर्पान्तादपि शब्दात् तत्र भवितुमर्हेत् इति विचार्य एतत् कथितं वर्तते। अतएव अत्र द्विशूर्पम् इति द्विकंशं द्विशूर्पम् इत्यादि विषये अत्र विचारयति ग्रन्थकारः यत् अत्र द्विगुनिमित्तता वर्तते द्वाभ्यां शूर्पाभ्यां क्रीतम् इत्यत्र, एवं रूपेण तत्र वर्तते। अतः तत्र तु भवितुमर्हेत् द्वाभ्यां शूर्पाभ्यां द्विशूर्पं द्विशूर्पेण क्रीतं द्वौ शूर्प्यम् इत्येव भवति। पूर्वोक्त उदाहरण ठय प्रत्ययस्य लुक् भवति प्रथमे उदाहरणे, किन्तु द्वितीय उदाहरणे न भवति। एवं एतद्विषये अतएव वार्तिककारेण उपपादितं यत् अर्थविशेषस्य असंप्रत्यय अतन्निमित्तादपि इति वचनसामर्थ्यात् यत्र तद्धितार्थात् द्विगुणा सह अर्थः न भिद्यते
तत्र स तद्धितः यस्य निमित्तं न भवति तस्मादपि दिगोः परस्य लुग कथनीयम् इति तस्य तात्पर्यं भवति। तो एवं द्वाभ्यां तत्र द्वयोः शूर्पयोः समाहारः द्विशूर्पम् अथवा द्वाभ्यां शूर्पाभ्यां क्रीतम् इति द्विशूर्पम्। अत्र तहितातोत्तरपदसमाहारे च इत्यनेन दिगुसमासः भवति। अतः द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पम् अथवा द्वयोः शूर्पयोः समाहारः द्विशूर्पम् द्विशूर्पेण क्रीतं द्विशूर्पम् इत्येव भवति। अत्र अर्थभेदः न भवति। समाहारात् दिगोः परस्तथितस्य लुग् भवत्येव, अत्र काचन अनुपत्तिः न भवति। वस्तुतः सूत्रे द्विगो इति षष्ठीम् आश्रित्य द्विगो निमित्तं यः तद्धिता इति व्याख्याय प्रथमं वार्तिकम् अत्र प्रत्याख्यातव्यम् इत्यपि अनेके टीकाकाराः एतद्विषये विचारितवन्तः। अग्रे तावत् भाष्यकारः वदति अर्थविशेष असंप्रत्यय अतन्निमित्तादपि। यथा अर्थविशेषस्य असंप्रत्ययः, असंप्रत्ययः नाम अप्रतीतिः, तत्र अतन्निमित्तादपि यत्र द्विगुनिमित्तता न वर्तते तस्यापि ग्रहणं भवति लुगर्थम्। एतस्य विषये किं प्रयोजनं वर्तते? उच्यते द्वयोः शूर्पयोः समाहारः द्विशूर्पी द्विशूर्प्या क्रीतम् इति विज्ञेय द्विशूर्पम् इत्येव यथा स्यात्। तात्पर्यं किम् अस्ति? द्वयोः शूर्पयोः समाहारः द्विशूर्पी इति भवति। अकारान्तोत्तरपदो द्विगुस्त्रियामिष्टा इति कृत्वा अत्र स्त्रीलिङ्गे द्विशूर्पी इति भवति। द्विगो इति किमपि कृते द्विशूर्प्या क्रीतम् इति विग्रहे सति द्विशूर्पम् इति भवति। अतः द्वाभ्यां शूर्पाभ्यां क्रीतमपि द्विशूर्पं भवति। किन्तु द्वाभ्यां शूर्पाभ्यां द्विशूर्पं द्विशूर्पेण क्रीतम् इति विग्रहे द्विशौर्पिकम् इत्येव भवति। द्विशूर्पं यथा तत्र लुक् प्रत्ययस्य लुक् न भवति, तत्र अतद्धितनिमित्तत्वात् इति एवं भाष्यकारः प्रतिपादयति। अग्रे तावत् भाष्यकारः पुनः विचारयति अथ क्रियमाणेऽपि तन्निमित्तग्रहणे कथम् इदं विज्ञायते तस्य निमित्तं तन्निमित्तं तन्निमित्तादिति आहुषित सह निमित्तं यस्य स सोऽयं तन्निमित्तः तन्निमित्तादिति। अर्थात तन्निमित्त इति शब्दे समासद्वयम्। एकः षष्ठी तत्पुरुष समासः तस्य निमित्तं तन्निमित्तं तस्मात् तन्निमित्तात्। एकः बहुव्रीहि समासः सह निमित्तं यस्य सः अयं तन्निमित्तः तस्मात् तन्निमित्तात्। तो अत्र तन्निमित्त शब्दे यदा वयं षष्ठी तत्पुरुष समासं स्वीकुर्मः तदा तस्य निमित्तम् अर्थात् द्विगोः निमित्तं यत् तद्धितं द्विगुनिमित्तस्य तद्धितस्य लुक् भवति इति तात्पर्यम् आयाति। या द्विगुः निमित्तं यस्य सः तन्निमित्तः अर्थात् द्विगुनिमित्तः तन्निमित्तात् द्विगुनिमित्तात् इति अर्थः तस्य भवति। भाष्यकारः एतद् विषये वदति भवतु नाम कोऽपि समासः षष्ठी तत्पुरुषो वा स्यात् बहुव्रीहिर्वा स्यात् अनेन किं नूतनम् आयाति किञ्चातः इति पदेन पृच्छति। स्वयमेव तस्य उत्तरमपि प्रयच्छति। भवतु नाम यदि अत्र षष्ठी तत्पुरुष समासः विज्ञायते तस्य निमित्तं तन्निमित्तं तस्मात् तन्निमित्तात् तर्हि अत्र कः दोषः? तदा उच्यते क्रियमाणे हि तन्निमित्त ग्रहणे अत्र प्राप्नोति द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पं द्विशूर्पेण क्रीतं द्वौशूर्पिकं त्रिशौर्पिकम्। अत्रापि अध्यर्थपूर्वार्दिगो लुगसंज्ञायाम् इति सूत्रेण तन्निमित्तस्य सत्वात् अत्रापि लोपः स्यात्। द्विशौर्पिकं त्रिशौर्पिकम् इत्यत्रापि लोपः स्यात्। अथ विज्ञायते सनिमित्तम् अस्य सोऽयं तन्निमित्तः तन्निमित्तादिति तदा दोषः न भवति, न दोषो भवति। अत्र विषये उच्यते
यथा तदा भाष्यकारः वदति यथा न दोषः तथा अस्तु, अर्थात यत् स्वरूपमादाय दोषस्य अभावः तत्स्वरूपमेव स्वीकरणीयम्। तात्पर्यम् अत्र बहुव्रीहि समासः स्वीकरणीयः। प्रश्नः भवति कुत एतत्? तदा उच्यते अर्थविशेष असंप्रत्यये अत्तन्निमित्तादपि। यदा अर्थविशेषस्य असंप्रत्ययः भवति तदा अन्निमित्तादपि कार्यं भवति। तो एवं तन्निमित्त विषये षष्ठी समास स्वीकारे कः दोषः, तत् बहुव्रीहि समास स्वीकारे कः दोषः तन्निमित्त शब्दे इति विषये अत्र विचारः सञ्जातः। भाष्यकारः अग्रे एतस्य विषये विचारयति यत् सूत्रं तु अध्यर्थपूर्व द्विगोर्लुगसंज्ञाम् इत्येव लिखितं वर्तते, तत्र तन्निमित्त इति शब्दस्य ग्रहणं नास्ति। अध्यर्थपूर्वात् दिगोः विहितः यः प्रत्ययः तद्धित् प्रत्ययः तस्य लुग् भवति इति तात्पर्यमायाति एतस्य सूत्रस्य। भवता तन्निमित्त विषये अत्र चर्चा कृता यत् तन्निमित्तस्य ग्रहणं करणीयम्। तो किं सिद्धान्ततया तन्निमित्त ग्रहणं कर्तुं शक्यते वा न वा शक्यते, कर्तव्यं वा न वा कर्तव्यम्, अत्र विचारः करणीयः। तत्तर्हि तन्निमित्त ग्रहणं कर्तव्यं भाष्यकारः कथयति तस्य आवश्यकता एव नास्ति, न कर्तव्यम्। तर्हि कथं? यतो हि अध्यर्थपूर्वात् दिगोः इत्यत्र दिगोः इति पञ्चमी स्वीक्रियते। तद्ध्यर्थभावात् दिगोः निमित्तस्य तद्धितप्रत्ययस्य लुग् भवति इति अर्थः स्यात्। तस्य तन्निमित्त ग्रहणस्य तस्य आवश्यकता स्यात्। दिगोर् इति पञ्चमी अत्र नास्ति। दिगोर् इति नैषा पञ्चमी। का तर्हि? सम्बन्धषष्ठी। दिगोः तद्धितस्य लुग् भवति। दिगोः तद्धित अर्थात दिगोः विहितः यः तद्धित प्रत्ययः तस्य लुग् भवति। दिगोः यः तद्धितः तस्य लुग् भवति। किं च दिगोः तद्धितः? तद्दिगुनिमित्तः। यस्मिन् दिगुः इत्येतत् भवति, यस्मिन् दिगु समासे अत्र प्रत्ययः भवति तत्र कर्तव्यम्। कस्मिंश्च एतद् भवति? प्रत्यये भवति। इदं तर्हि वक्तव्यम् अर्थविशेष असंप्रत्यये अतन्निमित्तादपि। एतद् वक्तव्यं करणीयं तर्हि यथा अर्थविशेष यत्र असंप्रत्ययः तत्र अत्यनिमित्तादपि लुग् भवति इति करणीयम्। उच्यते एतच्च न वक्तव्यम्। कथं? ये अस्माभिः त्रैशब्द्यं साध्यम्। त्रैशब्दम् अर्थात् त्रयः शब्दाः साध्याः वर्तन्ते। के च ते त्रयः शब्दाः? उच्यते द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पी इति भवति। नहीं, द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पम् इति जायते। तत्र सिद्धि कार्य भवति। द्वयोः शूर्पयोः समाहारः द्विशूर्पी, द्विशूर्प्या क्रीतम् इति द्विशूर्पम्। एवं त्रिशूर्प विषय इत्येव चिन्तनं वर्तते। तो अत्र त्रैशब्दम् अत्र साध्यं वर्तते। द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पम्, द्वयोः शूर्पयोः समाहारः द्विशूर्पी, द्विशूर्प्या क्रीतम् द्विशूर्पम् एवं त्रिशूर्पम्। तत्र किं करणीयमत्र? भाष्यकारः अग्रे प्रतिपादयति तत्र द्वयोः शब्दयोः समानार्थयोः एकेन विग्रहः करिष्यते। द्वयोः शब्दयोः समानार्थयोः अर्थात द्वाभ्यां शूर्पाभ्यां क्रीतम् अथवा द्विशूर्प्या क्रीतम् अत्र समानार्थता वर्तते। तो द्वयोः समानार्थयोः एकेन विग्रहः करिष्यते। एकेन नाम द्वाभ्यां शूर्पाभ्यां क्रीतम् इत्यनेन विग्रहः करिष्यते। अपरस्मात् उत्पत्तिर्भविष्यति।
अपरातस्मात् अर्थात् दुष्रूप्याकृतम् अत्रापि कार्यं भविष्यति। कथमिति अविरविक न्यायेन, तो अविरविक न्यायेन इत्यर्थः अर्थात् अविरिदेव तत्रापि गृह्यते इति कृत्वा अविरविक न्यायेन। तद् यथा अवेर मांसम इति विगृह्य अविक शब्दात् उत्पत्तिर्भवति। अवेर मांसम इति विग्रहे अविक इति शब्दः निष्पद्यते। तो अवेर मांस इति विगृह्य अविक शब्दात् उत्पत्तिर्भविष्यति। अत्र आविकम्, तो अत्र अवेर मांसम आविकम् इति भवति। एवमेव विहापि द्वाभ्यां शूर्पाभ्यां क्रीतम् इति विग्रहे द्विशूर्पम् इति भविष्यति। यदा द्वयोः शूर्पयोः समाहारः इति विग्रहे तदा द्विशूर्पी भवति, तर्हि द्विशूर्प्याक्रीतम्, तो द्विशूर्प्याक्रीतम् इति विगृह्य वाक्यमेव भविष्यति। अत्र द्विशूर्पम् इति न भविष्यति। द्विशूर्प्याक्रीतम् इति द्विशूर्पं या एतम् न भविष्यति, वाक्यमेव भविष्यति। कथं वाक्यमेव भविष्यति? उच्यते अनभिधानात्। अत्र नागेशः कथयति न तु वृत्तिः, अनभिधानात् तत्र वृत्तिर्न भवति, वाक्यमेव भवति। अग्रे तावत् उच्यते अध्यध पूर्वार्धिगोर् लुग् असंज्ञायाम् इत्युक्तं वर्तते। असंज्ञा इत्यस्य तात्पर्यं किं वर्तते? यदा तदा उच्यते पंचलौहितिकं कपालिकम्, अर्थात् पंचानां लोहितानां समाहारः पंचलोहितम्, पंचलोहितेन कृतं पांचलोहितिकम्। एवमेव पंचानां कलापानां समाहारः पंचकपालेन कृतं पांचकपालिकम्। अत्र सर्वत्र ठञ् प्रत्ययः अत्र संज्ञा विषये वर्तते अयं प्रयोगः, अतः अत्र लुग् न भवति। तेन पांचलोहितिकं पांचकपालिकम् इति रूपद्वयस्य सिद्धिः जायते। अग्रे तावत् वार्तिककारः कथयति संज्ञा प्रतिषेधानर्थक्यं च तन्निमित्तत्वात् लोपस्य। अतः संज्ञा विषये प्रतिषेधः यः क्रियते तस्य अनर्थक्यं वर्तते। कथं? लोपस्य तन्निमित्तत्वात्, तो यः लोपः वर्तते तन्निमित्तकः वर्तते। अतः अत्र संज्ञा प्रतिषेधः अनर्थकः वर्तते। संज्ञा प्रतिषेधः अनर्थकः किं कारणं? तन्निमित्तत्वात् लोपस्य न अन्तरेण तद्धितं, तद्धितस्य च लुकं द्विगुः संज्ञा अस्ति। तद्धितम् अन्तरा, यावत् तद्धित प्रत्ययस्य विधानं न भवति तावत् तद्धित प्रत्ययं विना। तद्धितस्य च लुकं द्विगुः संज्ञा अस्ति। तद्धितस्य लुक् भवति, द्विगुः संज्ञा अपि भवति। या तस्मात् उत्पद्यते नासौ तन्निमित्तं स्यात्। या तस्मात् उत्पद्यते असौ तस्य निमित्तं न भवति, वह तन्निमित्तं न भवति। इदं तर्हि स्यात् पंचानां लोहितानां समाहारः पंचलोहितिः पंचलोहित्याक्रीतम् इति अत्र विग्रहः क्रियते। तर्हि का हानिः? उच्यते अत्रापि पंचलोहितम् इत्येव भवितव्यम्, अर्थात् अत्रापि पंचलोहितम् एव भवितव्यम्। तत्र कथं भवितव्यम्? उच्यते उक्तं हि एतत् अर्थविशेष असंप्रत्यय अत्यनिमित्तत्वादपि। यथा अर्थविशेषस्य अत्र असंप्रत्ययः भवति तदा अत्यनिमित्तादपि कार्यं जायते इति वार्तिककारः अत्र पूर्वमेव प्रतिपादितवान्। अतः अत्र तथा बोध्यम् अर्थविशेष असंप्रत्यये अत्यनिमित्तादपि कार्यं भवति। एवं रीत्या एतस्य प्रतिपादनं भगवता भाष्यकारेण कृतम्। अग्रे अत्रैव एकम् अपरमपि वार्तिकं विद्यते। उक्तं
संख्यात्वे प्रयोजन तस्माद् यहाध्यर्थ ग्रहणानर्थक्य। उक्तम संख्यात्वे अध्यर्थ ग्रहणस्य प्रयोजनम्, अर्थात अध्यर्थ शब्दः संख्यावाची अपि भवति। यथा एकः द्वौ त्रयः तथैव अर्थः इत्यपि संख्यावाचकः वर्तते। तर्हि संख्यावाचकत्वेनैव तस्य ग्रहणं स्यात्। पृथक्तया कथम् एतस्य ग्रहणं कृतं वर्तते इति प्रश्नः जायते अध्यर्थ-शब्दस्य। अत्र उच्यते उक्तं संख्यात्वे प्रयोजन तस्मादिहाध्यर्थ ग्रहणम् अनर्थक्यम्। उक्तं संख्यात्वे अध्यर्थ ग्रहणस्य प्रयोजनम्, अर्थात् संख्यात्वे अध्यर्थ ग्रहणस्य प्रयोजनं कथितं वर्तते। किम् उक्तम्? अध्यर्थ ग्रहणं च समासकन विध्यर्थम लुकि च अग्रहणम्। अर्थात अध्यर्थ ग्रहणमत्र समासकन विधानार्थं वर्तते। यदा तस्य लुकि भवति तदा च अग्रहणं, तस्य ग्रहणं न करणीयं भवति। तस्मात् इह अध्यर्थ ग्रहणानर्थक्यम्, अर्थात अध्यर्थ ग्रहणस्य आवश्यकता नास्ति, संख्यात्वेनैव तस्यापि ग्रहणं स्यात् इति कश्चन कथितवान्। अर्थात कस्यचित् मतमादाय अत्र भाष्यकारस्य कथनं वर्तते। तस्मात् इह अध्यर्थ ग्रहण अनर्थक्यम्। एवं भाष्यकारः अध्यर्थ ग्रहणस्य प्रत्याख्यानं विदधाति। तस्मात् इह अध्यर्थ ग्रहणम् अनर्थकं द्विगोरित्येव रुक्स्यात्। द्विगोरित्येव एतत् कथनीयम्। अध्यर्थ शब्दस्यापि अत्र संख्यावाचकत्वात्, अर्थात् अध्यर्थ पूर्वः यत्र समासः सोऽपि तत्पुरुषसंज्ञकः भवेत्। एवं रीत्या अत्र कार्यं स्यात्। पृथक्तया अध्यर्थ ग्रहणस्य आवश्यकता नास्ति एवं प्रतिपादितवान्। एवं रीत्या एतस्य सूत्रस्य विचारः अत्र समागतः। अनेन ज्ञायते यत् अध्यर्थपूर्वदिगोर्लुगसंज्ञायाम् इति सूत्रे तन्निमित्तग्रहणं न करणीयम्। दिगो इति षष्ठी स्वीकृते तेनैव तस्य कार्यस्य सिद्धिः स्यात् इति स्पष्टं भवति। अपि च अत्र अध्यर्थ शब्दोऽपि न ग्राह्यः। अध्यर्थ इत्यस्यापि संख्यात्वेन ग्रहणं भवति, तेनैव कार्यं स्यात्। अतः अत्र एतस्य ग्रहणं न करणीयम् इत्यपि भाष्यकारः प्रतिपादितवान्। तो अत्र केवलं द्विगोर्लुगसंज्ञाम् इत्येव सूत्रं करणीयम् इति अनेन फलति। किन्तु अत्र विचारणीयं वर्तते यत् अध्यर्थ शब्दः संख्यात्वेन ग्रहीतुं शक्यते न वा। यतो हि संज्ञा विधायकं सूत्रं वर्तते बहुगणवतुडति संख्या। तो बहुगणवतुडति संख्या इति सूत्रे अध्यर्थ शब्दस्य अग्रहणात् तस्य संख्या संज्ञा न भवितुमर्हति। अपि च केवलम् अध्यर्थ शब्दः यथा तत्र कश्चन कहति एकं फलं मह्यं ददातु, सः कथयति यत्र द्वौ जनौ विद्येते, अतः अर्धम् अर्धम् उभाभ्यां देयम् इत्यपि तत्र कृत्वा तेन अर्ध इति शब्दोऽपि संख्यात्वेन गृहीतः शक्यते इति वक्तुं तत्र शक्यते। तथापि अत्र अध्यर्थ शब्दस्य केवले संख्यार्थे एव प्रयोगः नास्ति, समभाग विषयेऽपि प्रयोगः भवति। अतः अत्र केवलं सांख्यात्वेन तस्य ग्रहणं सम्भवं नास्ति। तत्र द्विगुसमासस्यापि स्थितिर्न भवितुमर्हेत् इति कृत्वा अध्यर्थपूर्वादपि
तद्धित प्रत्यय से लुगार्थम अध्यर्थ शब्द अत्र उपदेष्टत्र सूत्रे ग्रहीतव्य एव इति प्रतिभाति। एवं संख्या कार्य ज्ञापनार्थम अध्यर्थ ग्रहण अत्र न भवितुम् अर्हति। एवं अत्र तादृशं यद्वार्तिकं तत्करणीयमेव। एवं रूपेण अपि तत्र कैयटोपि कथयति बहुगणिति सूत्रे इदम् उक्तं न च संख्याकार्याभाव ज्ञापनार्थम अध्यर्थ ग्रहणस्य इह प्रयोजनं कन समासा भाव प्रसंगात् तस्मात् तत्रत्यं वार्तिकमेव कर्तव्यं तस्मिन् सति इह अध्यर्थ ग्रहणम् अनर्थकं दुगा लुका सिद्धत्वात् इत्येव रूपेण तस्य प्रत्याख्यान विषयेपि अत्र अयं ग्रन्थः भाष्यग्रन्थः अत्र सिद्धः भवति। किन्तु अत्र यः काशिकाकारः स समाहितवान् ज्ञापकार्थम् अत्र अध्यर्थ ग्रहणं वर्तते। क्वचित् संख्या कार्यं न भवति यथा संख्यायाः क्रियाभ्याः वृत्तिगणने कृत्वा शुचि इत्यत्र संख्या शब्देन अत्र अध्यर्थ शब्दस्य ग्रहणं न भवति। एवं रीत्या तदर्थम् एतत् सूत्रम् आवश्यकं भवति इति प्रतिपादितम्। अग्रे तावत् सूत्रं वर्तते विभाषा कार्षापण सहस्राभ्याम्। एतत् सूत्रस्य विषये पूर्वं काशिका दृष्ट्या वयं विचारयामः। काशिकाकारः कथयति अध्यर्धपूर्वात् द्विगोश्च परस्य द्विगोश्च कार्षापण सहस्रान्तात् उत्तरस्य आर्हीय प्रत्ययस्य विभाषा लुग् भवति। अर्थात यह समासः अध्यर्धपूर्वः भवेत् अथवा द्विगुपूर्वः भवेत् तत्र उत्तरपदत्वेन कार्षापण शब्दः सहस्रांत शब्दो वा स्यात् सहस्र शब्दो वा स्यात् तदा तस्य अर्हीय प्रत्ययस्य विकल्पेन लुग् भवति। एकदा लुग् भवति एकदा न भवति। पूर्वोणि तत्र पूर्वसूत्रं यद् वर्तते अध्यर्थपूर्व द्विगो लुग संज्ञायां तेन सूत्रेण नित्यम् अत्र लुगः प्राप्ति आसीत्। किंतु अत्र किंचित अत्र विकल्पेन कार्य विधानार्थम अत्र तथा ग्रहणं कृतं वर्तते। अध्यर्थपूर्वात् द्विगोश्च कार्षापण सहस्रात् उत्तरस्य आर्ह्य प्रत्ययस्य विभाषा लुग् भवति। पूर्वेण लुक् नित्ये प्राप्ते विकल्प्यते। तो अध्यर्थ कार्षापणम् एवं अध्यर्थ कार्षापणिकम् अर्थात यदा अत्र लुक् भवति तर्हि तत्र अध्यर्थ कार्षापणम् इति भवति। अग्रे एवमेव अत्र द्विकार्षापणम् द्वाभ्यां कार्षापणाभ्यां क्रीतम् इति विग्रहे अत्र अनेन सूत्रेण प्रत्ययस्य लुग् भवति तेन द्विकार्षापणं भवति। यदा लुग् न भवति तदा द्विकार्षापणिकम् इति जायते। औपसंख्यानिकस्य टीटनः लुक् औपसंख्यानिकस्य टीटन इति प्रत्ययस्य अत्र लुग् भवति। अलुक् पक्षे च प्रतिः आदेशः विकल्पितः। अत्र कार्षापण इत्यस्य स्थाने तत्र प्रतीति आदेशः भवति। अलुक् पक्षे च प्रतिः आदेशः विकल्पेन भवति। अध्यर्थ प्रतीकम् एवं रूपेण अत्र प्रयोगते। एकदा अध्यर्थ कार्षापणिकम् अध्यर्थ कार्षापणम् एकदा अध्यर्थ प्रतीकम् एवं द्विप्रतीकम् त्रिप्रतीकम् एवं रूपं भवति। सहस्रान्तात् शब्दात् यथा अध्यर्थ सहस्रम् इति शब्दः वर्तते तो अध्यर्थ सहस्रम् आश्रित्य यत् कार्यं क्रियते
तद्विषये अत्र उच्यते यत् अध्यर्ध सहस्रेण क्रियते क्रीतम इति अध्यर्ध सदृशम सहस्रम अध्यर्ध सहस्रम यदा अत्र प्रत्ययः भवति तर्हि अध्यर्ध सहस्रम यदा प्रत्ययस्य लुक् भवति तदा अध्यर्ध सहस्रम एवमेव द्विसहस्रम द्विसहस्रम इत्यपि वर्तते अलुक् पक्षे संख्याया संवत्सरश्च इत्युत्तर पदवृत्तिः अलुक् पक्षे अत्र उत्तर पदवृत्तिः भवति संख्याया संवत्सरस्य च इत्यस्थ एवं एतद्विषयत्र विचारः आगतः अग्रे तावत् काशिकाकारः प्रतिपादयति सुवर्णशतमानयो रूपसंख्यानम् अत्र सुवर्णशब्दस्यापि ग्रहणं भवति शतमानशब्दस्यापि ग्रहणं भवति तेन अध्यर्थेन सुवर्णेन क्रीतम् अध्यर्थसुवर्णम् अध्यर्थसौवर्णिकम् एवं द्विसुवर्णेन क्रीतं द्विसुवर्णं द्विसौवर्णिकम् एवं अध्यर्थ शतमानेन कृतम् अध्यर्धशतमानम् अध्यर्धशातमानम् एवं अत्र एते प्रयोगाः दर्शिताः सन्ति एवमेव द्विशतमानं द्विशातमानं पाणिन् अत्र परिमाणान्तस्य उत्तरप्रदेशे अत्रापि अत्र बोध्यम् एवं रूपेण अत्र विचारः काशिकाकारेण एतस्मिन् सूत्रे विहितः वर्तते भाष्यकारः केवलम् एकमेव वार्तिकम् अत्र उत्थापितवान् कारशापणसहस्राभ्यां सुवर्णशतमानयोः रूपसंख्यानम् अर्थात् यथा कारशापणसहस्रशब्दस्य ग्रहणम् अत्र वर्तते तथैव सुवर्णशब्दस्य शतमानशब्दस्य अनयोः अपि तत्र ग्रहणं कर्तव्यं तेन कारशापणसहस्राभ्यां सुवर्णशतमानयोः रूपसंख्यानम् इति कर्तव्यम् अर्थात् अत्र यथा तत्र अध्यर्थकारशापणम् अध्यर्थसहस्रम् इति भवति तथैव अत्रापि सुवर्ण अध्यर्थसुवर्णम् अध्यर्थसौवर्णिकम् अध्यर्थ एवं तो अध्यर्थशतमानम् अध्यर्थशातमानम् द्विशतमानं द्विशातमानम् अत्र अनयोः एवं रूपेण ग्रहणं भवति अत्र अध्यर्थेन सुवर्णेन क्रीतम् इति विग्रहे अत्र द्विगुसमासः ठयः लुक् भवति अलुक् पक्षे परिमाणान्तस्य इति सूत्रेण उत्तरपदवृद्धिः भवति तेन अध्यर्थसौवर्णिकम् इति जायते एवमेव अध्यर्थशातमानम् इति भवति अत्र शतमान इति सूत्रेण अत्र कार्यं जायते तो एवं विचारः अत्र सूत्रे कृतः वर्तते अग्रे अत्रैव सूत्रं वर्तते द्वित्रिपूर्वान् निष्कात् इति सूत्रमस्ति अत्रैव भाष्यकारः द्वितीयं सूत्रं विस्ताच्य इति सूत्रद्वयमादाय अत्र व्याख्यानं विहितम् अनयोः द्वयोः सूत्रयोः काशिकायां यथा विचारः तथा उच्यते द्विगोः इत्येव द्वित्रिपूर्वात् द्विगोः निष्क्रान्तात् आर्ह्य प्रत्ययस्य विकल्पेन लुक् भवति द्विनिष्कं द्विनैष्किकम् एवमेव त्रिनिष्कं त्रिनैष्किकम् एतानि उदाहरणानि अत्र दत्तानि सन्ति बहुपूर्वात् चेति वक्तव्यम् इति वार्तिकेन तु बहुशब्दस्यापि अत्र ग्रहणं भवति तेन बहुनिष्कं बहुनैष्किकम् अत्रापि परिमाणान्तस्य इति सूत्रेण अत्र उत्तरपदवृद्धिः भवति एवमेव अग्रे तावत् सूत्रं यत् विस्ताच्य इति वर्तते तत्रापि द्वित्रिपूर्वात् निष्कात् इति सूत्रात् द्वित्रिपूर्वात् इत्यस्य चकारेण अनुवृत्तिर्जायते तेन द्वित्रिपूर्वात् अत्र विस्तान्तात् द्विगोः समासात् तत्र द्विगोः परस्य अत्र हीय प्रत्ययस्य विभाषा लुक् भवति
तो एवं अत्र विचारः भवति। तेन अत्र प्रयोगः ये सिद्ध्यन्ति द्विविस्तं द्विवैस्तिकं त्रिविस्तं त्रिवैस्तिकं बहुविस्तं बहुवैस्तिकम् एव रूपेण एते प्रयोगाः अत्र दत्ताः सन्ति। अत्र भाष्यकारः अनयोः सूत्रयोः व्याख्यानं विदधन् कथयति। द्वित्रिभ्यां द्वैयोग्यम् अर्थात द्वित्रिभ्यां यदुच्यते तत्र द्वैयोग्यम् एतत् द्रष्टव्यम्। प्रश्नः भवति द्वैयोग्यम् इत्यस्य किं तात्पर्यम्, किमिदं द्वैयोग्यम् इति उच्यते। द्वयोः योगयोः भवन् द्वियोगम्। यदा द्वयोः योगयोः सम्बन्धयोः भवम् उत्पद्यते स अनुभवः। तो एवं अत्र एतत् सूत्रस्य विषये विचारः सञ्जातः। एवं द्वित्रिभ्यां यदुच्यते द्वैयोग्यम् एतद् द्रष्टव्यं। किमिदं द्वैयोग्यम् इति उच्यते यदा द्वयोर्योगयोः भवन् द्वियोगम्। द्वियोगस्य भावः द्वैयोग्यम् इति वियोगशब्दस्य पदार्थः वर्तते। तो अत्र एतस्य विषये भाष्यकारः कथयति द्वयोः योगयो भवन् द्वियोगं द्वियोगस्य भावः द्वैयोग्यम् इति भवति। अर्थात् तत्र लुप्तो भवति। द्वेषं च विजानीयात् अविशेषेत उत्तरं द्वित्रिभ्याम् इति। अत्र यद् वार्तिकं वर्तते द्वित्रिभ्यां द्वैयोग्यम् इत्यस्य प्रत्याख्यानं विदधाति भाष्यकारः। द्वेषं विजानीयात् अविशेषेण उत्तरं द्वित्रिभ्याम् इति। अत्र द्वेषं विजानीयात् अर्थात द्वेषत्वेन तस्य ग्रहणं करणीयम्। एते उत्तरं त्रिभ्यां तत्र एवमुच्यते द्वेषं विजानीयात् विशेषण उत्तरं द्वित्रिभ्याम् तत्र आचतं। तदा आचार्य सुहृद् भूत्वा अन्वाचष्टे द्वित्रिभ्यां द्वयोरन्यम्। एवं अत्र वक्तुं शक्यते यत् यः आचार्यः अत्र तथा स्वीकृत्य कार्यं कृतवान् तेन अत्र ज्ञायते। अतएव अत्र उक्तं तत्र आचार्य सुहृद् भूत्वा अन्वाचष्टे द्वित्रिभ्यां द्वैयोग्यम्। द्वित्रिभ्यां द्वैयोग्यं भवति। तत्र च बहुग्रहणं कर्तव्यम्। बहुनिष्कं बहुनैशिकं बहुविस्तं बहुवैस्तिकम् इत्यत्रापि तेन सिद्ध्यति। तो एवं भाष्यकारः अत्र सूत्रद्वयम् आदाय एवं भूतं व्याख्यानं कृतवान्। अग्रे तावत् सूत्रं वर्तते खार्याईकन्। खार्याईकन् इत्यस्य विषयः भवति। अत्र वार्तिकः एतस्य व्याख्यानं विदधाति यत् अध्यर्थपूर्वात् दिगोः इत्येव अध्यपूर्वप्रातिपदिकात् दिगोश्च खारिशब्दात् आर्येषु अर्थेषु ईकन् प्रत्ययः भवति। अत्र ईकन् प्रत्यय विषये अत्र चिन्तनं वर्तते। अध्यर्थ खारीकं द्विखारीकम् इति उदाहरणम् अत्र वर्तते। अत्र अध्यर्थ खार शब्दात् अत्र ईकक् प्रत्यय कृते सति स्वादिकार्यके च कृते सति अध्यर्थ खारीकं भवति। तो एवं खार्याईकन् इति विषये अत्र वर्तते। अध्यर्थ खारीकं द्विखारीकं केवलाच्चेति वक्तव्यं केवल खारीकं। तो एवं अग्रे तावत् एतद्विषये प्रतिपादयति अत्र काशिकाकारः केवलायाश्चेति वक्तव्यं। केवल खारी शब्दादपि कार्यं भवति। काकिण्यश्चोपसंख्यानम् अर्थात काकणी शब्दस्यापि ग्रहणं भवति। यथा खारी शब्दस्य ग्रहणं तथैव काकणी शब्दस्यापि भवति। तेन अत्र
कणिकीयम काणिकीयम त्रिकाणिकीयम इति विग्रहो। तो इत्थम एतत्सूत्रस्य विषये व्याख्यानम् आयातम्। भाष्यकारः अत्र कथयति कार्याईकन केवलाश्च अर्थात अध्यर्थपूर्वात् दिगोः परात् यः वर्तते तस्य ग्रहणम् आदाय अत्र सूत्रं प्रवर्तते, तेन खारिकम् इत्यभिसिद्ध्यते। अत्र विषये अत्र भाष्यकारः समादधाति यत् कदाचित् केवलात् खार्या शब्दादपि कार्यं भवति, तेन खारी शब्दात् तत्र ठक् प्रत्यये सति खारीकम् इति रूपं जायते। अग्रे वार्तिककारः कथयति यत् काकर्ण्याश्चोपसंख्यानम् अर्थात् काकर्ण्याः च उपसंख्यानं कर्तव्यम्। एवं रीत्या अत्र विचारः कर्तुं शक्यते। अग्रे तावत् वार्तिकं भवति काकर्ण्याश्चोपसंख्यानं, काकर्णी शब्दस्य उपसंख्यानं करणीयम्। अध्यर्थ काकर्णी एवं एतद्विषये भाष्यकारः उपादयति काकर्ण्याश्च उपसंख्यानं काकर्ण्याश्च उपसंख्यानं कर्तव्यम्। अध्यर्थ काकर्णीकं द्विकणिकीयम्। तो अग्रे तावत् अत्रैव उच्यते केवलायाश्च, केवलायाश्चेति वक्तव्यं। केवल काकर्णी शब्दादपि कार्यं भवति अत्र उच्यते काकर्णीकम् इत्यपि भवति। इत्थम् अत्र एतत्सूत्रस्य विषये काशिकाग्रन्थे भाष्यग्रन्थे च विचारः वर्तते। सूत्रे तावत् भाष्यकारः अत्र द्वित्रिपूर्वान् निष्क्रामात् किं करणीयमस्ति अत्र केवलादपि काकणी शब्दात् खारी शब्दात् कार्यं भवति। यदा काकणीकम् अत्र काकणी शब्दादेव अत्र प्रत्ययः संजातः ठक् प्रत्ययः तर्हि काकणीकम् इति जायते। तो एवं एतत्सूत्रस्य विचारे संजातः अग्रे सूत्रं वर्तते शाणाद्वा। शाणद्वा इति सूत्रस्य अर्थः वर्तते अध्यर्थपूर्वात् दिगो इत्येव। शाण शब्दात् अध्यर्थपूर्वात् दिगोराः अत्र एवं अत्र शाण शब्दात् अध्यर्थपूर्वात् दिगोः आर्ह्येषु अर्थेषु वा यत् प्रत्ययः भवति विकल्पेन भवति। अयं यत् प्रत्ययः ठयः अपवादः भवति। अग्रे तावत् उच्यते यत् अध्यर्थपूर्वात् दिगोः शाण शब्दात् अध्यर्थपूर्वात् दिगोः आर्ह्येषु अर्थेषु वा अर्थविकल्पेन यत् प्रत्ययः भवति तस्मिन् अत्र एवं भूते शब्दे अर्थात् अत्र अध्यर्थशाण शब्दात् किं भवति यदा यत् प्रत्ययः तर्हि अध्यर्थशाण्यम् इति जायते। यदा अण् प्रत्ययः तदा अध्यर्थसाणम् इति जायते। तो एवं अत्र शाण शब्द विषये अत्र विचारः आयातः। तेन अत्र अध्यर्थशाणम् अध्यर्थशाण्यं द्विशाणं त्रिशाणम् एवं रूपेण एते शब्दाः अत्र कृताः वर्तते। अत्रैव एकं वार्तिकं वर्तते क्षतिपूर्णार्थस्वरूपं वार्तिकं शताच्चेति वक्तव्यम्। अर्थात् अध्यर्थपूर्वकात् शतशब्दादपि अत्र प्रत्ययः अर्थात् ठगादयः प्रत्ययः मुय् अथवा मुय् प्रत्ययः एते ये प्रत्ययाः विहिताः सन्ति ते भवन्ति। तेन अध्यर्थशतं द्विशत्यं द्विशतं त्रिशत्यं त्रिशतम् एकदा यत् प्रत्ययः अपरपक्षे अण् प्रत्ययः
एवं एतस्य सूत्रस्य काशिका दृशा व्याख्यानं जातम्। अधुना उच्यते भाष्य दृष्ट्या व्याख्या शाणादवा भाष्यकारः कथयति न केवलं शाणशब्दस्य ग्रहणं करणीयम् अपि तु शतशाणाभ्यां वा इति वदति। अर्थात् शब्दात् शाणशब्दात् विहिता ये प्रत्ययाः ते भवन्ति। अर्थात् अध्यर्धशतकं षोडशशतकम् एवं अग्रे तावत् भाष्यकारः कथयति शतशाणाभ्यां वा इति वक्तव्यम्। अध्यर्धशतम् अध्यर्धशत्यं पंचशतं पंचसत्यं। तो एवं अत्र शाण शब्दस्य विषये चिन्तनं जातम्। अधुना उच्यते द्वित्रिपूर्वादणच यदा अयमेव तत्र परिभाषावाचक तत्र क्षमतां तो अत्रापि अत्र द्वित्रिपूर्वात् यः अत्र शाण शब्दः वर्तते तत्रापि यत्र कार्यं जायते तेन द्विशाणं त्रिशाणं द्वैशाणं त्रिशाणं यदार्थात् यदा लुग् भवति तदा द्विशाणं त्रिशाणं यदा लुग् न भवति तदा द्वैशाणं त्रैशाणम् इति जायते। एवमेव द्विशाण्यं त्रिशाण्यम् इति रूपम्। अग्रे तावत् एवं विचारः आयाति यत् अत्र शाणाद् वा इति सूत्रे न केवलं शाणशब्दस्य ग्रहणं भवति अपि तु शतशब्दस्यापि ग्रहणं भवति। तेन अत्र एतस्मिन् विषये तत्र यथा अध्यार्धादिपूर्वात् दिगुपूर्वात् शाणशब्दात् अत्र यत् प्रत्ययः भवति विकल्पेन पक्षे अत्र लोपोपि जायते तेन अर्ध्यर्धशत्यम् अर्धशतं द्विशत्यं द्विशतं त्रिशत्यं त्रिशतम् इति ग्रहणं कर्तुं शक्यते। अतएव अत्र शताच्चयति इत्यतः शतशब्दस्यापि ग्रहणं तथैव व्यवहारे भवति। तेन तत्र अस्मिन् विषये अत्र शतशब्दस्य ग्रहणं विधाय एवं व्याख्यानं भगवता भाष्यकारेण विहितम्। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारत।